श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 28-तमः सर्गः। भरताय रामागमनकथनम्। अयोध्यान्तु समालोक्य चिन्तयामास राघवः। चिन्तयित्वा हनूमन्तम् उवाच प्लवगोत्तमम्। जानीहि कच्चित् कुशली जनो नृपतिमन्दिरे शृङ्गिबेरपुरं प्राप्य गुहं गहनगोचरम्। निषादाधिपतिं ब्रूहि कुशलं वचनान्मम। श्रुत्वा तु मां कुशलिनम् अरोगं विगतज्वरं भविष्यति गुहः प्रीतः सममात्मसमः सखा। अयोध्यायाश्च ते मार्गं प्रवृत्तिं भरतस्य च निवेदयिष्यति प्रीतः निषादाधिपतिः गुहः। भरतस्तु त्वया वाच्यः कुशलं वचनान्मम। सिद्धार्थं शंसमां तस्मै सभार्यं सह लक्ष्मणम्। हरणं चापि वैदेह्याः रावणेन बलीयसा। सुग्रीवेण च संसर्गं वालिनश्च वधं रणे। मैथिल्यन्वेषणं चैव यथा चाधिगता त्वया। लङ्घयित्वा महातोयम् आपगापतिमव्ययम्। उपयानं समुद्रस्य सागरस्य च दर्शनम्। यथा चकारितः सेतुः रावणश्च यथा हतः। वरदानं महेन्द्रेण ब्रह्मणा वरुणेन च। महादेवप्रसादाच्च पित्रा मम समागमम्। उपयातञ्च मां सौम्य भरतस्य निवेदय। सह राक्षसराजेन हरीणां प्रवरेण च। एतच्छ्रुत्वा यमाकारं भजते भरतस्तदा। स च ते वेदितव्यः स्यात् सर्वं यच्चापि मां प्रति। जित्वा शत्रुगणान् रामः प्राप्य चानुत्तमं यशः। उपयाति समृद्धार्थः सह मित्रैः महाबलैः। ज्ञेयाश्च सर्वे वृत्तान्ताः भरतस्येङ्गितानि च। तत्त्वेन मुखवर्णेन दृष्ट्या व्याभाषणेन च। सर्वकामसमृद्धं हि हस्त्यश्वरथसङ्कुलम्। पितृपैतामहं राज्यं कस्य नावर्तयेन्मनः। सङ्गत्या भरतः श्रीमान् राज्यार्थी चेत् स्वयं भवेत्। प्रशास्तु वसुधां कृत्स्नाम् अखिलां रघुनन्दनः। तस्य बुद्धिं च विज्ञाय व्यवसायं च वानर। यावन्न दूरं याताः स्मः क्षिप्रम् आगन्तुमर्हसि। इति प्रतिसमादिष्टः हनूमान् मारुतात्मजः। मानुषं धारयन् रूपं
अयोध्यां त्वरितो ययौ अथोत्पपातवेगेन हनुमान् मारुतात्मजः गरुत्मानिव वेगेन जिघृक्षन् भुजगोत्तमम् लङ्घयित्वा पितृपथं भुजगेन्द्रालयं शुभं गङ्गायमुनयोर्मध्यं सन्निपातमतीत्य च शृङ्गिबेरपुरं प्राप्य गुहम् आसाद्य वीर्यवान् स वाचा शुभया हृष्टः हनुमान् इदमब्रवीत् सखा तु तव काकुत्स्थः रामः सत्यपराक्रमः सहसीतः स सौमित्रिः स त्वां कुशलमब्रवीत् पञ्चमीम् अद्य रजनीम् उषित्वा वचनान् मुनेः भरद्वाजाभ्यनुज्ञातम् द्रक्ष्यस्यद्यैव राघवम् एवमुक्त्वा महातेजाः सम्प्रहृष्टतनूरुहः उत्पपातमहावेगः वेगवान् अविचारयन् सोपश्यद्रामतीर्थं च नदीं वालुकिनीं तथा गोमतीं तां च सोपश्यत् भीमं सालवनं तथा प्रजाश्च बहुसाहस्राः स्फीतान् जनपदानपि स गत्वा दूरमध्वानं त्वरितः कपिकुञ्जरः आससादद्रुमान् फुल्लान् नन्दिग्रामसमीपगान् स्त्रीभिः सपुत्रैर्वृद्धैश्च रममाणैः स्वलङ्कृतान् सुराधिपस्योपवने यथा चैत्ररथे द्रुमान् क्रोशमात्रे त्वयोध्यायाः चीरकृष्णाजिनाम्बरम् ददर्श भरतं दीनं कृशम् आश्रमवासिनम् जटिलं मलदिग्धाङ्गम् भ्रातृव्यसनकर्षितं फलमूलासिनं दान्तं तापसं धर्मचारिणम् समुन्नतजटाभारं वल्कलाजिनवाससं नियतं भावितात्मानं ब्रह्मर्षिसमतेजसम् पादुके ते पुरस्कृत्य शासन्तं वै वसुन्धरां चातुर्वर्ण्यस्य लोकस्य त्रातारं सर्वतोभयात् उपस्थितम् अमात्यैश्च शुचिभिश्च पुरोहितैः बलमुख्यैश्च युक्तैश्च काषायाम्बरधारिभिः न हि ते राजपुत्रं तं चीरकृष्णाजिनाम्बरं परिभोक्तुं व्यवस्यन्ति पौरा वै धर्मवत्सलाः तं धर्ममिव धर्मज्ञम् देहवन्तमिवापरम् उवाच प्राञ्जलिर्वाक्यम् हनुमान्मारुतात्मजः वसन्तं दण्डकारण्ये यं त्वं चीरजटाधरम् अनुशोचसि काकुत्स्थं
स त्वां कुशलमब्रवीत्। प्रियम् आख्यामि ते देवा शोकं त्यजसु दारुणम्। अस्मिन् मुहूर्ते भ्रात्रा त्वं रामेण सह सङ्गतः। निहत्य रावणं रामः प्रतिलभ्य च मैथिलीम्। उपयाति समृद्धार्थः सह मित्रैः महाबलैः। लक्ष्मणश्च महातेजाः वैदेही च यशस्विनी। सीता समग्रा रामेण महेन्द्रेण यथा शची। एवमुक्तो हनुमता भरतो भ्रातृवत्सलः। पपात सहसा हृष्टः हर्षान्मोहं जगामः। ततो मुहूर्तादुत्थाय प्रत्याश्वस्य च राघवः। हनूमन्तमुवाचेदं भरतः प्रियवादिनम्। अशोकजैः प्रीतिमयैः कपिम् आलिङ्ग्य सम्भ्रमात्। सिषे च भरतः श्रीमान् विपुलैराश्रबिन्दुभिः। देवो वा मानुषो वा त्वम् अनुक्रोशादिहागतः। प्रियाख्यानस्य ते सौम्य ददामि ब्रुवतः प्रियम्। गवां शतसहस्रं च ग्रामाणां च 100 परम्। सुकुण्डलाः शुभाचाराः भार्याः कन्याश्च 16। हेमवर्णाः सुनासोरुः शशिसौम्याननाः स्त्रियः। सर्वाभरणसम्पन्नाः सम्पन्नाः कुलजातिभिः। निशम्य रामागमनं नृपात्मजः कपिप्रवीरस्य तदद्भुतोपमम्। प्रहर्षितो रामदिदृक्षयाभवत् पुनश्च हर्षादिदमब्रवीद्वचः। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 28-तमः सर्गः।